नवतितमः सर्गः। भरद्वाजाश्रमं गत्वा कोशादेव नरर्षभः जनं सर्वमवस्थाप्य जगाम सह मन्त्रिभिः पद्भ्यामेव तु धर्मज्ञो न्यस्तशस्त्रपरिच्छदः वसानो वाससेक्षौमे पुरोधाय पुरोहितं ततसन्दर्शने तस्य भरद्वाजस्य राघवः मन्त्रिणस्तानवस्थाप्य जगामानुपुरोहितं वसिष्ठमथ दृष्ट्वैव भरद्वाजो महतपाः सञ्चचालासनात्तूर्णं शिष्यानघ्यमिति ब्रुवन् समागम्य वसिष्ठेन भरतेनाभिवादितः अबुध्यत महातेजाः सुतं दशरथस्य तम् ताभ्यामर्घ्यं च पाद्यं च दत्त्वा पश्चात्फलानि च आनुपूर्व्याच्च धर्मज्ञः पप्रच्छ कुशलं कुले अयोध्यायां बले कोशे मित्रेष्वपि च मन्त्रिषु जानन् दशरथं वृत्तं न राजा न मुदाहरत् वसिष्ठो भरतश्चैनं पप्रच्चतुरनामयं शरीरेऽग्निषु शिष्येषु वृक्षेषु मृगपक्षिषु ततेति तु प्रतिज्ञाय भरद्वाजो महायशाः भरतं प्रत्युवाचेदं राघवस्नेहबन्धनात् किमिहागमने कार्यं तव राज्यं प्रशासतः एतदा चक्ष्व सर्वं मे न हि मे शुध्यते मनः सुषुवेयममित्रघ्नं कौसल्यानन्दवर्धनं भ्रात्रा सह सभार्यो यश्चिरं प्रव्राजितो वनं नियुक्तस्त्रीनिमित्तेन पित्रायोऽसौ महायशाः वनवासी भवेतिह समाखिल चतुर्दश कच्चिन्न तस्यापापस्य पापं कर्तुमिच्छसि अकण्टकं भोक्तुमनाराज्यं तस्यानुजस्य च एवमुक्तो भरद्वाजं भरतप्रत्युवाचः पर्यश्रुणयनो दुःखात् वाचा संसज्जमानया अतोऽस्मि यदि मामेवं भगवानपि मन्यते तो न दोषमाशङ्के मैवं मामनुषाधिः न चैतदिष्टं माता मे यदवोचन्मदन्तरे नाहमेतेन तुष्टश्च न तद्वचनमाददे अहं तु तं नरव्याघ्रम् उपयाथ प्रसादकः प्रतिनेतुमयोध्यायां पादौ चास्याभिवन्दितुं तं मामेवं गतं मत्वा प्रसादं कर्तुमर्हसि शंस मे भगवन् रामः क्व सम्प्रति महीपतिः वसिष्ठ भर्याचितो भगवांस्ततः उवाच तं भरद्वाजः प्रसादाद्भरतं वचः त्वय्येतत् पुरुषव्याघ्रयुक्तं राघववंशजे
गुरुवृत्तिर्दमश्चैव साधूनां चानुयायिता जाने चैतन्मनस्तं ते दृढीकरणमस्विति अपृच्छं त्वां तवात्यर्थं कीर्तिं समभिवर्धयन् जाने च रामं धर्मज्ञं ससीतं सह लक्ष्मणम् अयं वसति ते भ्राता चित्रकूटे महागिरो श्वस्तु गन्तासीतं देशं वसाद्य सह मन्त्रिभिः एतं मे कुरु सुप्राज्ञ कामं कामार्थकोविद ततस्ततेत्येवमुदारदर्शनः प्रतीतरूपो भरतो ब्रवीत्वचः चकारबुद्धिं च तदाश्रमे तदा निशानिवासाय नराधिपात्मजः इत्याशे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे नवतितमः सर्गः